घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति घवां पथिः फल्गुनीनामसि त्वं तदर्यमन्वरुणमित्रचारु तन्द्वा वेघुं सन्निधारगुं सनीनां जीवाजीवन्दमुपसंविशेम येनेमा विश्वा भुवनानि सञ्जिता यश्च देवा अनुसंयन्धि चेदः अल्यमाराजाचरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति अर्यम्णे स्वाहा फल्गुनीभ्यः स्वाहा पशुभ्यः स्वाहा
मम जन्मनक्षत्रदोषवशाद् समस्तदोषान्नाशय नाशय सर्वकार्यानुकूलं प्रयच्छ प्रयच्छ सर्वत्र विजयं प्रयच्छ प्रयच्छ सकलचिन्तितमनोरथान् साधय साधय पूर्ववल्गुनी नक्षत्रदेवतायै अर्यम्णे नमः।